व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकरुचिरे पुण्डरीके निषण्णः अम्लान श्रीरमृतवृषैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपुटले सम्बद्धः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते। नवेति विभाषा इति सूत्रस्य व्याख्यानं साम्प्रतं प्रचलति। तत्र विचारः सञ्जातः यत् अत्र नवेति विभाषायाम् अर्थसंज्ञाकरणम् इति विषये विचारः सञ्जातः। तत्र तस्मिन् विषये भगवान् भाष्यकारः सम्यक् विचार्य अनन्तरं वदति अत्र नवेति इत्यनेन अर्थग्रहणाय कस्यचित् नूतनस्य वचनस्य विधानस्य आवश्यकता नास्ति, अपितु लोकतः एव सिद्धं भवति। गौरित्यम् आह इति गोशब्दात् इति करणाः प्रयुज्यमानः गोशब्दः स्वस्मात् पदार्थात् तत्र आत्मानं प्रत्यावयति और अनन्तरं च तत्र पदार्थात् प्रच्युतः असौ अर्थपदार्थकता या तस्याः वर्तते, तस्य केवलं तस्य शब्दस्य तत्र अर्थं विहाय केवलं शब्दमेव प्रतिपादयति इति शब्दकरणात्। एवम् अत्रापि नवा इति शब्दात् यत् इति करणं वर्तते तेन अत्र नवा शब्दात् इति करणः प्रयुज्यमानः नवा शब्दं स्वस्मात् पदार्थात् प्रत्यावयति। सः असौ स्वस्मात् पदार्थ प्रच्युतः यः सौ शब्द पदार्थता तस्याः लौकिकम् अर्थं सम्प्रत्यायति। अर्थात् नव इति शब्देन इति करणात् केवलं नवेत्यर्थस्य निषेधविकल्पकात्मस्य ग्रहणं भविष्यति। एवं रूपेण लोकतः सिद्धं भवति इति प्रतिपादयति भाष्यकारः। अत्र अग्रेपि विचारः वर्तते। सोऽपि विचारः ह्यस्तने सञ्जातः यत् समानशब्दप्रतिषेधोऽपि करणीयः। यथा नवा कुण्डिका नवा घटिका इत्यत्र नवा इति शब्देन तत्र निषेधविकल्पयोर्ग्रहणं न स्यात्, अथवा नवा इत्यनेन तत्र यतोहि नवशब्दः तत्र नूतनस्य वाचकः। नवा कुण्डिका नवा घटिका इत्यत्र तत्र नूतना कुण्डिका नूतना घटिका एवं रूपेण ज्ञानं भवति, तस्य प्रतिषेधः करणीयः। यदि एतेषां विभाषा संज्ञा न स्यात्। विभाषादिक्समासे बहुव्रीहौ दक्षिणपूर्वस्यां शालायाम् अत्र तत्र अचिरकृतायां सम्प्रत्ययः न स्यात्, एतदर्थं तथा क्रियते। भाष्यकारः एतस्यापि समाधानं विहितवान्। नवा विधिपूर्वकत्वात् प्रषेध सम्प्रत्ययो यथा लोके नवा एष दोषः किं कारणं विधिपूर्वकत्वात्। विधाय किंचित् नवा इत्युच्यते तेन प्रतिषेधवाचिनः सम्प्रत्ययः भवति। तद् यथा लोके ग्रामो भवता गन्तव्यो नवा न इति गम्यते। अर्थात् अत्र विधिपूर्वक प्रयोगः वर्तते। किंचित् विधायैव नवा इति उच्यते। अर्थात् तेन किं भवति, प्रतिषेधवाचिनः एव ज्ञानं भवति। यथा लोके प्रयोगः वर्तते
भवता ग्रामः गन्तव्यः न वा इत्यनेन ज्ञायते न गन्तव्यः। अत्र नव इति पदेन तत्र नूतनस्य ज्ञानं न भवति किन्तु निषेधस्यापि ज्ञानं भवति। अत्र भगवान् भाष्यकारः यद्यपि चिन्तयति येन न वा इत्युक्ते लोके प्रतिषेधवाचिनः सम्प्रत्ययः भवति, एतस्य किं कारणं? तदा भाष्यकारः समाहितवान् यत् विलिङ्गं हि भवान् लोके निर्देशं करोति। अत्र किमस्ति? समानलिङ्गनिर्देशः वर्तते, तत्र विलिङ्गः निर्देशः वर्तते। अंगे ही समानलिङ्गो निर्देशः क्रियतां प्रयुज्य तत्र प्रत्यग्रवाचिनः सम्प्रत्ययः भविष्यति। यदा समानलिङ्गकस्य निर्देशः भवति तदा प्रत्यग्रवाचिनः अर्थात् नूतनवाचिनः अर्थस्य ग्रामः भवति। यदा ग्रामो भवतः गन्तव्यः न वा, अत्र प्रत्यग्रस्य अर्थात् नूतनस्य अर्थस्य ज्ञानं जायते। अत्र भाष्यकारः तत्र प्रश्नम् उत्थापयति, एतच्चैव न जानीमः क्वचित् व्याकरणे समानलिङ्गो निर्देशः क्रियते, अर्थात् कुत्र समानलिङ्गः निर्देशः क्रियते। तदा भाष्यकारः एतस्य विषये समाधानं वदति, अपि चात्र कामचारः प्रयुक्तः, अर्थात् प्रयुक्तः एतस्मिन् विषये स्वेच्छा भवति शब्दानाम् अभिसम्बन्धे। तद् यथा यवागुर्भवता भोक्तव्या न वा इत्युच्यते चेत् यदा यवागु शब्दः भुजिनः सम्बध्यते तदा भुजिर् न वा शब्देन तत्र विशेष्यते। तत्र न वा तदा प्रतिषेधवाचिनः, अर्थात् न वा शब्दस्य योगा यदा भुज धातोर्भवति यवागुर्भवता भोक्तव्या न वा तदा निषेधवाचिनः, अर्थात् यदा क्रियया सह सम्बन्धः भवति न वा इति पदस्य तदा प्रतिषेधवाचिनो ग्रहणं भवति। यदा तत्र द्रव्येण तस्य प्रयोगः भवति तदा नूतनः अर्थः गम्यते। तत्र यथा भाष्यकारः प्रतिपादयति यवागुर्भवता भोक्तव्या न वा तो नेति गम्यते। यदा यवागु शब्दः न वा शब्देन अभिसम्बध्यते न भुजिना तदा प्रत्यर्घवाचिनः सम्प्रत्ययः भवति। यथा यवागुर्न वा भवता भोक्तव्या, अत्र प्रत्यग्रस्य अर्थात् नूतनस्य अर्थस्य ज्ञानं भवति। एवं अत्रापि तथैव वर्तते। न चेह वयं विभाषा ग्रहणेन सर्वादीनि अभिसम्बध्नीमः। अत्र यथा विभाषादिक समासे बहुव्रीहि इति सूत्रे अत्र तत्र विभाषा ग्रहणेन सर्वादीन्यभिसम्बध्नीमः इति न सम्बध्नीमः। दिक् समासे बहुव्रीहौ सर्वादीनि विभाषा भवन्ति। एवं तत्र वर्तते। तो दिक् समासे बहुव्रीहौ सर्वादीनि विभाषा भवन्ति, अर्थात् विकल्पेन तेषां सर्वनाम संज्ञा भवति। तो किं तर्हि भवति? तत्र भवति अभिसम्बध्यते। दिक् समासे सर्वादीनि भवन्ति विभाषा एवं रूपेण तत्र ज्ञानं भवति। यदा सर्वादीनि इत्यत्र सम्बन्धः स्यात् तदा तत्र तथा ज्ञानं न स्यात्, किन्तु अत्र सर्वादीनि तत्र सर्वादीनि इत्यनेन सम्बन्धः न भवति विभाषापदस्य, अपितु तत्र भवन्ति इति क्रिया अभिसम्बन्धः भवति। तेन दिक् समासे सर्वादीनि भवन्ति विभाषा एवं रूपेण ज्ञानं जायते। तो इत्थं विचारः तत्र पूर्वदिने सञ्जातः, अधुना इत्यस्मात् अग्रे विचारः क्रियते। विध्यनित्यत्वमनुपपन्नं प्रतिषेध संज्ञाकरणात्। अत्र यह विधि विधीयते तत्र विभाषा इति वचनं भवति, तत्र निषेधार्थस्य प्रतीतिः भवेत्, वैकल्पिकस्य अर्थस्य प्रतीतिर्न स्यात् इति विषये चिन्तनमस्ति। विध्य नित्यत्वम् अनुपपन्नं प्रतिषेध संज्ञाकरणात्। यदा प्रतिषेध संज्ञाकरणं भवति तदा प्रतिषेधः गम्यते, विधिर्नैव गम्यते।
कथम विधेय अनित्यत्वं नोपपद्यते सुषाव शुशुवतुः शुशुवुः शिश्वाय शिश्वीयतुः शिश्वयुः। अत्र विभाषाश्वे इति सूत्रेण अत्र वैकल्पिकं संप्रसारणं जायते। तत्र संप्रसारणस्य वैकल्पिकः निषेधः भवति इति तत्र ज्ञायते, न तु वैकल्पिक विधि भवति इति ज्ञानं भवति। कथं किं कारणं तत्र एतादृशं ज्ञानं भवति? विधेः ज्ञानं कथं भवति, प्रतिषेधस्य ज्ञानं कथं भवति? एतस्मिन् विषये भाष्यकारः कथयति तत्र किं कारणं। तदा भाष्यकारः समाधाति यत् प्रतिषेध संज्ञाकरणात्, यतो हि प्रतिषेधस्यापि विभाषा इति संज्ञा भवति, तेन प्रतिषेधः गम्यते, अत्र न तु विधिः गम्यते। प्रतिषेधस्य इयं संज्ञा क्रियते, तेन विभाषा प्रदेशेषु प्रतिषेधस्यैव सम्प्रत्ययः स्यात्। विभाषा प्रदेश अर्थात यस्मिन् सूत्रे विभाषा पदस्य कथनं वर्तते सर्वत्र निषेधस्य ज्ञानं स्यात्, विधेर्ज्ञानं न स्यात् इति कथनस्य आशयः। भाष्यकारः एतस्मिन् विषये समादधाति सिद्धं तु प्रसज्य प्रतिषेधात्। सिद्धमेतत् अर्थात एतस्मिन् विषये अधिकं चिन्तनम् आवश्यकं नास्ति, एतत् तु सिद्धमेव। तत् प्रश्नः भवति कथं सिद्धम्? उत्तरं भवति प्रसज्य प्रतिषेधात्, अर्थात प्राप्तौ सत्यां निषेधः। यदा प्राप्तिरेव न स्यात् तर्हि निषेधः कथं स्यात्? विधाय किंचित् न वा इत्युच्यते तेन उभयं भविष्यति। किंचित् विधाय यदा उच्यते विभाषा भवति इति, तदा उभयम् इत्युच्यते, उभयं भवति, अर्थात प्रतिषेधो भवति विधिरपि भवति। विभाषाश्वे इति सूत्रेण संप्रसारणमपि जायते, पक्षे तत्र निषेधोऽपि भवति। तेन यदा संप्रसारणं भवति तदा सुषाव शुशुवतुः शुशुः इति रूपं जायते। यदा निषेधः भवति तदा शिश्वाय शिश्वीयतुः शिश्वीयुः इति रूपं जायते। एवं अत्र समाधानं कृतं वर्तते। तथापि अत्र विचारः भवति विप्रतिषिद्धं तु भवति, अर्थात अत्र विप्रतिषिद्धं भवति एक विषयोः विधिप्रतिषेधयोः विरोधात्। विप्रतिषिद्धं कथं भवति? अत्र विधिप्रतिषेधयोः विरोधः भवति, अतः इति विपरीतं दृश्यते। विधिः भविष्यति निषेधोऽपि कथं भवितुमर्हति? यदा यदा विधिर्भवति तर्हि विधिरेव स्यात्, यदा निषेधः भवति निषेधः एव स्यात्। विधिरपि भवेत् निषेधो भवति इति विप्रतिषिद्धम् इति तात्पर्यम्। अतः भाष्यकारः कथयति अत्र न ज्ञायते केन अभिप्रायेण प्रसजति केन निवृत्तिं करोति, अर्थात कम अभिप्रायम् आदाय अत्र विधिर्जायते, कम वा अभिप्रायम् आदाय अत्र निषेधः प्रवर्तते इति विषये अत्र ज्ञानं न भवति। भाष्यकारः एतस्य विषये कथयति न वा प्रसंगसामर्थ्यादन्यत्र प्रतिषेधविषयात्, अर्थात न वा एष दोषः, अत्र कश्चन दोषः नास्ति। किं कारणं? प्रसंगसामर्थ्याच्च विधिर्भविष्यति अन्यत्र प्रतिषेधविषयात्, अर्थात यदा तस्य यादृशः प्रसंगः भवति तादृशी विधि भवति। यथा अत्र विभाषाश्वे इत्यत्र पश्यतु, अत्र संप्रसारणस्य प्रसंगः, तेन श्वी इत्यस्य धातोः स्थाने अत्र प्रसंग तत्र संप्रसारणं भवति, तेन सुषाव शुशुवतुः शुशुः इति रूपं जायते। यदा तत्र प्रसंगसामर्थ्य विधिर्भवति अन्यत्र प्रतिषेधविषयात्, यतोहि पक्षे तत्र प्रतिषेधः भवति, अर्थात एकस्मिन् पक्षे तत्र विधि एकस्मिन् पक्षे च प्रतिषेधः, तो प्रतिषेध सामर्थ्याच्च प्रतिषेधो भविष्यति अन्यत्र विधि विषयात्, विधि विषयः अन्यत्र वर्तते। तो एवं समाधानम् एतस्य भवितुमर्हति।
भाष्यकारः पुनरपि अत्र चिन्तयति तदेतत् को सिद्धं भवति य अप्राप्ते विभाषा या हि प्राप्ते विभाषा कृत सामर्थ्यस्तत्र पूर्वेण विधिरिति कृत्वा प्रतिषेधस्यैव संप्रत्ययः स्यात्। अर्थात तदेतत् को सिद्धं भवति या अप्राप्ते विभाषा वा या हि प्राप्ते विभाषा। या अप्राप्ते विभाषा तत्र विधिर् स्यात् या हि प्राप्ते विभाषा तत्र निषेधः स्यात्। तो अत्र कृत सामरस्यस्य पूर्वेण विधिरिति कृत्वा अर्थात पूर्वेण अर्थात अप्राप्ते विधि प्राप्ते च प्रतिषेधः एवं रूपेण अत्र कश्चन विचारः कर्तुं शक्यते। किन्तु किं स्यात् तत्र भाष्यकारः कथयति एतदपि सिद्धं भवति। कथं तत्र तत्र संज्ञयैव सिद्धं भवति। कथं संज्ञयैव सिद्धं भवति विभाषेति महती संज्ञा क्रियते संज्ञा च नाम यतो न लघिया। विभाषा इति महती संज्ञा वर्तते। महती संज्ञा नाम बृहदाकार संज्ञा वर्तते। एतस्य स्वरूपं बृहत् वर्तते। तत्र बृहत् वर्तते एतस्य किं तात्पर्यं यतो हि संज्ञार्चानां यतो न लघीया। संज्ञायाः स्वरूपम् एतादृशं स्यात् लघु स्यात्। यथा घु संज्ञा घ संज्ञा टी संज्ञा एवं भूता संज्ञा तत्र लघवः सन्ति। तादृशी एवं भूता अपि संज्ञा लघ्वी भवेत् किन्तु तत्र तथा नास्ति। इयं तु संज्ञा तत्र महती संज्ञा वर्तते। एतस्याः महत्याः संज्ञायाः किं प्रयोजनं कुत एतत् तदुच्यते लघ्वर्थं हि संज्ञाकरणम्। तत्र महत्याः संज्ञायाः करणे तत् प्रयोजनम् उभयोः संज्ञा यथा स्यात्। उभयोः अर्थात तत्र विधेरपि संज्ञा स्यात् अर्थात विभाषायाः अपि संज्ञा स्यात् निषेधस्यापि संज्ञा स्यात्। उभयोः संज्ञा यथा नेति च वेति च। नेति अर्थात निषेधस्य विभाषा संज्ञा भवति वेति अर्थात विकल्पस्य विभाषा संज्ञा भवति। तत्र या तावत् अप्राप्ते विभाषा तत्र प्रतिषेध्यं नास्ति इति कृत्वा वा इत्यनेन विकल्पो भविष्यति। प्राप्तो सत्यां निषेधः यदा सः विधि तत्र प्राप्तः एव न भवति तर्हि निषेधः कथं स्यात्। तो अप्राप्तस्य कार्यस्य विषये यत्र विभाषा इति कथनं वर्तते तत्र विकल्पः भविष्यति अर्थात् तत्र विधिरेव स्यात्। यत्र तु कार्यं प्राप्तं वर्तते तत्र विभाषा कथनं वर्तते तर्हि तत्र निषेधस्य उपस्थितिर्भवति। या हि प्राप्ते विभाषा तत्र उभयम् उपस्थितं भवति नेति च वेति च अर्थात निषेधस्यापि उपस्थितिः भवति विकल्पस्यापि उपस्थितिः भवति। तत्र न इत्यनेन प्रतिषिद्धे वा इत्यनेन विकल्पः भविष्यति। तो न इत्यनेन पूर्वं प्रतिषेधः भवति पश्चात् व इत्यनेन विकल्पः भवति अर्थात विधे प्रतिषेधः पूर्वं प्रवर्तते अनन्तरं तत्र विधि प्रवर्तते इति तात्पर्यं जायते। इत्थमेव भवत्येव सर्वत्र भवति। यथा प्रथमचरं तयाल्पार्धः कतिपयनेमाश्च इत्यत्र प्रथमशब्दात् तत्र अप्राप्त विभाषा वर्तते। तत्र प्राप्ता एव नास्ति। तत्र अनेन सूत्रेण तत्र सर्वादीनि तत्र सर्वनाम संज्ञा भवति। एवं नेम विषये किमस्ति पूर्वसूत्रेण तत्र सर्वनाम संज्ञा प्राप्ता भवति। अनेन तत्र तस्मिन् विषये निषिध्यते तेन एकदा तत्र सर्वनाम संज्ञा न भवति तेन नेमाः इति रूपं निष्पद्यते। अनन्तरं तत्र संज्ञायाः प्रवृत्तिर्भवति तेन वैकल्पिकस्य प्रवृत्तिर्जायते तेन नेमे इत्यपि रूपं भवति। तो इत्थं भाष्यकारः अत्र समाहितवान् अर्थात यत्र तावत् कार्यस्य प्राप्तिर्नास्ति तत्र विभाषा यत् कथनं तत्र विधिरेव उपस्थितः भवति अतः तत्र विधिर्भजायते। किन्तु यत्र कार्यस्य प्राप्तिर्वर्तते तत्र विभाषायाः कथनं वर्तते तत्र निषेधोपि उपतिष्ठति अथ च तत्र विकल्पोपि उपतिष्ठति। तेन पूर्वं निषेधस्य प्रवृत्तिर्जायते अनन्तरं विकल्पस्य प्रवृत्तिर्जायते इत्थं भवति। एवमपि इति विषये भाष्यकारः पुनरपि तत्र वार्तिककारेण तत्र प्रश्नम् उपस्थापयति
विधि प्रतिषेधयो युगपत वचनानुपपत्ति ही। विधि प्रतिषेध युगद वचनम नोपपद्यते, अर्थात विहिरपि स्यात् निषोधोऽपि स्यात् इति एक कालावच्छेदन कथं भवितुम् अर्हति। विधिर्वा भवेत् निषेधो वा भवेत्। यथा अत्र विभाषासु इति विषये एव यदा विधि स्यात् तर्हि शुशाव शुशुवतु शुशु इति भवेत्। निषेधः स्यात् तर्हि शिश्वा शिश्वीयातुः शिश्वीयुः इति स्यात्। किन्तु एक कालावच्छेदेन रूपद्वयस्य सिद्धिः कथं भवितुम् अर्हति। किं कारणं न भवति प्रश्नः भवति तत्र। भवति चेत् नो प्रतिषेध, अर्थात यदा विधिर्जायते तर्हि प्रतिषेधः न भवेत्, यदा प्रतिषेधः भवेत् तर्हि विधिर्न स्यात्। तो एक कालावच्छेदेन उभयोः कथनं कथं भवितुम् अर्हति। भाष्यकारः तत्र तस्मिन् विषये अपरमपि विचारं प्रस्तौति वार्तिककारमाध्यमेन। नेति चेत् विधिर्न सिद्ध्यति, अर्थात निषेधश्चेत् प्रवर्तते तर्हि विधिरेव न स्यात्, केवलं निषेधस्यैव प्रवृत्तिः स्यात्। अत्र समाधानं भवति सिद्धं तु पूर्वस्योत्तरेण बाधितत्वात्। सिद्धमेतत् कथं पूर्वं विधिम् उत्तरो विधिर्बाधते, अर्थात यह पूर्वः विधि तम उत्तरः यह विधि सह विधि पूर्वं विधिं बाधते। इति करणः अर्थ निर्देशार्थे इत्युक्तम्। इति करणमत्र अर्थ निर्देशार्थे वर्तते, अर्थात यत्र पूर्वं विधिः यदा यह विधि पूर्वं प्राप्नोति सह विधि उत्तरेण विधिना बाध्यते इत्यर्थः। एवं रूपेण तत्र समाधानम् अत्र दत्तं वर्तते। फलतः अत्र न कश्चन दोषः। तात्पर्यम् अत्र कैयटः सम्यक् वदति तस्मिन् विषये। सः प्रतिपादयति यत्र उभयत्र विभाषासु प्रतिषेधेन समीकृते विषये पश्चात् विकल्पः प्रवर्तते। यत्र उभयत्र विभाषा वर्तते, प्राप्ताप्राप्त विभाषा। यतो विभाषा विषये तत्र स्वरूपत्रयं भवति, अप्राप्त विभाषा, प्राप्त विभाषा, प्राप्ताप्राप्त विभाषा। एतेषाम् उदाहरणं तत्र वर्तते एव। यदा सामान्यरूपेण अप्राप्त विभाषायाः उदाहरणं वर्तते तावत् तत्र तीयसंज्ञित्सुवा इति वर्तते। अत्र तीय प्रत्यान्तस्य द्वितीय तृतीय इत्यादि शब्दाः ये सन्ति तत्र न केनापि सर्वनाम संज्ञायाः प्राप्तिर्भवति। तीयसंज्ञित्सुवा इत्यनेन वा इति कथनेन तत्र अप्राप्त विभाषायाः स्वरूपं भवति। अप्राप्त विभाषायाः स्वरूपस्य सत्त्वात् तत्र केवलं विधिः प्रवर्तते। अत्र अप्राप्त विभाषा वर्तते। प्राप्त विभाषायाः विषयः वर्तते। यदा समज्ञाधनाख्यायाम् अत्र प्राप्त विभाषा वर्तते। स्वशब्दस्य सर्वत्र सर्वनाम संज्ञा नित्या प्राप्ता भवति, किन्तु अत्र तत्र ज्ञातिधनान्यवाचिनः विषये एव यदा स्वशब्दः आत्मा अर्थे आत्मीय अर्थे भवति तदा वैकल्पिकी संज्ञा भवति, अर्थात विकल्प्यते। तत्र निषेधस्य प्रवृत्तिर्जायते। किन्तु प्रथम चरम तयाल्पार्थ कतिपय नेवांश इत्यत्र तु प्राप्ताप्राप्त विभाषा वर्तते। प्रथम चरम अत्र प्रथम चरमादि शब्देषु तत्र अप्राप्त विभाषा, तत्र केनापि सूत्रेण सर्वनाम संज्ञाः प्राप्तिर्नास्ति। किन्तु तत्रैव पठितः यः नेम शब्दः तस्मिन् विषये तत्र प्राप्त विभाषा वर्तते। तत्र नेम शब्दात् सर्वनाम संज्ञाः प्राप्ति गणसूत्रेण वर्तते एव, तो तस्य निषेधः भवति। अत्र प्राप्ताप्राप्त विभाषा वर्तते। अतएव कैयटः कथयति उभयत्र विभाषासु प्रतिषेधेन समीकृते विषये पश्चात् विकल्पः प्रवर्तते इत्यर्थः। यदि तु पूर्वं विकल्पः प्रवर्तते पश्चात् प्रतिषेधः तदा विकल्प प्रवृत्तिः अनर्थकैव स्यात्। आनुपूर्वी च या संज्ञा विभाषा संज्ञा विधौ
आश्रिता सही प्रदेश वाक्येषु आश्रियते। उभयत्र विभाषार्था चेयम संज्ञा, अर्थात यम संज्ञा या वर्तते स उभयत्र विभाषार्था वर्तते। प्राप्त विभाषा विषये तस्याः प्रयोजनं नास्ति, अप्राप्त विभाषा विषये तस्याः प्रयोजनं नास्ति। अतएव कथयति प्राप्त विभाषायाम अप्राप्त विभाषायां च संज्ञाकरणस्य अनुपयोगात्। अतएव भाष्यकारः एतस्य सूत्रस्य प्रत्याख्यानमपि विदधाति यत् अप्राप्त विषये अप्राप्त विषये तथा ही प्राप्त विभाषासु पक्षे निवृत्तिः क्रियते। प्राप्त विभाषा विषये किं पक्षे निवृत्तिः क्रियते, पक्षे तत्र न प्रवर्तते, तो पक्षे प्रवृत्ति स्वतः एव सिद्धा भवति, अतएव सूत्रस्य आवश्यकता न जायते। एवं अप्राप्त विभाषासु विषयेपि तथा वर्तते, पक्षे कार्यस्य प्रवृत्तिः जायते, पक्षान्तरे तु अप्रवृत्ति स्थितैव स्वयमेव वर्तते, अतः संज्ञाकरणस्य किमपि प्रयोजनं नास्ति। विभाषाश्वे इत्यत्र तु यदि विमुखेन विभाषा श्रुतिः प्रवर्तते तदा पित्सेव संप्रसारणं विभाषा स्यात्, कित्सु यजादित्वान्नित्यमेव स्यात्। यदि प्रतिषेध मुखेन प्रवृत्तिः तदापि कित्से विकल्प वैकल्पिकी प्रवृत्ति स्यात्, पित्सु न स्यात्। संज्ञाकरणे तु पूर्वं प्रतिषेधे कित्सु प्रवृत्तेः पश्चात् विमुखेन सर्वत्र पक्षे संप्रसारणं प्रवर्तनात् इह सिद्ध्यति। यदा तु प्रतिलक्ष्यं भेदेन विभाषा इत्यस्य व्यापारः तो क्वचित् विधिमुखेन क्वचित् प्रसिमुखेन तदा संज्ञाकरणमन्त्रेणापि सिद्ध्यति। अशिष्योऽयं योगः, अर्थात् एतस्य सूत्रस्य आवश्यकता नास्ति इति भाष्यकारेण सम्यक्तया प्रतिपादितवान्। अतएव अत्र भाषा अत्र भाष्यकारः एतस्मिन् विषये सम्यक् प्रतिपादयति, अग्रे एतत् सर्वं स्पष्टं भवति। अतएव प्राप्तविभाषा विषये अप्राप्तविभाषा विषये च एतस्य सूत्रस्य आवश्यकतां निराकृत्य भाष्यकारः एतत् सूत्रं प्रत्याख्यातवान्। तस्यापि कथनम् अग्रे भविष्यति, कथं प्रत्याख्यानं भवति, किन्तु अनन्तरं प्राप्त विभाषा विषये एतस्य सूत्रस्य चरितार्थता भाष्यकारेण अपि स्वीकृता वर्तते। अग्रे वयं तत्र विचारं करिष्यामः। अग्रे विचारः भवति तत्र साध्वनुशासनेऽस्मिन् शास्त्रे विभाषा तस्य साधुत्वम् इति वार्तिकम्। अर्थात् साध्वनुशासनेऽस्मिन् शास्त्रे यस्य विभाषा क्रियते स विभाषा साधु स्यात्। अत्र साध्वनुशासने इत्यस्य किं तात्पर्यम्, अर्थात् शास्त्रं किं करोति, साधु शब्दानाम् अनुशासनं करोति। अतः साध्वनुशासनेऽस्मिन् शास्त्रे इत्यस्य तात्पर्यं साधुत्व प्रतिपादकं यत् शास्त्रं व्याकरणशास्त्रं वर्तते, तो साधुत्वस्यैव प्राधान्यं, तत्र साधुत्वस्य प्राधान्यं वर्तते, तो साधुत्वस्य प्रदा विकल्पेन संबंधः स्यात्, न तु तदंगभूतायां समास संज्ञादीनां तत्र संबंधः भवति। अर्थात् यस्य विभाषा क्रियते स विभाषा तत्र साधु भवति। समासश्चैव हि विभाषा क्रियते, तेन समासस्य विभाषा साधुत्वं स्यात्। यथा वैकल्पिक तत्र राज्ञः पुरुषः राजपुरुषः इति तत्र राज्ञः पुरुषः इति वाक्यमपि भवति, राजपुरुषः इति समस्तोऽपि शब्दः भवति, तो उभयस्य साधुत्वं साध्यते। कथं, तत्र समासशास्त्रस्य वैकल्पिक प्रवृत्तेः सत्वात्। अत्र पुनः विचारः भवति, अस्तु भवतु न तत्र साधुत्वं, किन्तु यः साधु सः प्रयुक्ष्यते, असाधु न प्रयुक्ष्यते। यतोहि तत्र विचारः भवति लोके, साधुभिरेव वर्तितव्यं न साधुभिः, अर्थात् साधु शब्दैरेव व्यवहारः करणीयः, असाधु शब्दैः व्यवहारः न करणीयः। अतएव भाष्यकारः कथयति यः साधु सः प्रयुक्ष्यते,
असाधु न प्रयोक्ष्यते। यह साधु शब्दः तस्य प्रयोगः भविष्यति, यह असाधु शब्दः तस्य प्रयोगः न भविष्यति। अग्रेपि तथैव आक्षेपः भवति, न चैव कदाचित् राजपुरुषः इत्येतस्याम् अवस्थायाम् असाधुत्वम् इष्यते। तत्र राजपुरुषः इति साधु भवति। राजपुरुषः इति शब्दः यत्र समासः सञ्जातः तत्र कदापि असाधुत्व प्रतीतिर्नैव जायते। राजपुरुषः अयं शब्दः साधुः इत्येव प्रतीतिर्जायते। तो अत्र असाधुत्वं कथमपि न भवितुम् अर्हति। अतः भाष्यकार न चैव कदाचित् राजपुरुषः इत्येतस्याम् अवस्थायाम् असाधुत्वम् इष्यते, अर्थात सर्वदा तत्त्वस्य साधुत्वमेव भवति। अपि च द्वेधा अप्रतिपत्ति, तो द्वैधम शब्दानाम् अप्रतिपत्ति स्यात्। कथम द्वैधम शब्दानाम् तत्र अप्रतिपत्ति स्यात्? इच्छामश्च पुनर्विभाषा प्रदेशे द्वैधम शब्दानां प्रतिपत्ति स्यादिति। एतच्च यत्र विभाषा शब्दस्य प्रयोगः वर्तते तत् यतो हि निषेधस्य विकल्पस्य च विभाषा संज्ञा जायते, तदा निषेधस्य प्रवृत्तिर्जायेत विभाषा शब्दस्य श्रवणात्, निषेधस्य तत्र विधेयः प्रवृत्तिर्जायेत, तर्हि किं स्यात्? अतः भाष्यकारः द्वैधं शब्दानाम् अप्रतिपत्तिः स्यात्। इच्छामश्च पुनर्विभाषा प्रदेश द्वैधम शब्दानां प्रतिपत्तिः स्यात् इति। एतच्च न सिद्ध्यति। कथं सिद्ध्येत? विप्रतिषेधात्। तत्र तस्य पुनः कार्याः शब्दाः विभाषा असौ समासं निवर्तयति। यस्य पुनः कार्याः शब्दाः, तो कार्याः शब्दाः अत्र तदर्थं तत्र किं करणीयम्? एवं भूताः शब्दाः कार्याः विभाषा असौ समासं निवर्तयति। अत्र विभाषा शब्दः तत्र समासस्य निवृत्तिं विदधाति। भाष्यकारः अत्र विचारयति, यस्यापि नित्याः शब्दाः तथाप्येष दोषो न भवति। कथं? न विभाषाग्रहेण साधुत्वं संबध्यते। किं तर्हि? समास संज्ञा विषयते, समास इत्येषा संज्ञा विभाषा भवति। अत्र किं तात्पर्यम्? अर्थात् पक्षद्वयम्, शब्दाः अनित्याः, शब्दाः नित्याः। अतएव यस्य पुनः कार्याः शब्दाः विभाषा असौ समासं निवर्तयति। यस्य अर्थात यस्य सिद्धान्त यथा नैयायिकाः वैशेषिकाः शब्दानाम् अनित्यत्वं स्वीकुर्वन्ति, तो तेषां मते शब्दाः यतो हि अनित्याः, अतः विभाषा असौ विभाषा अर्थात विभाषा संज्ञा समासं विभाषा या कथनं यत्र वर्तते तत्र समासं निर्वर्तयति, अर्थात समासं तत्र साधयति। यस्यापि नित्याः शब्दाः तथाप्येष दोषो न भवति। कथं? न विभाषाग्रहेण साधुत्वं संबध्यते। अत्र विभाषाग्रहेणेन साधुत्वस्य अभिसंबन्धः तत्र न क्रियते। किं क्रियते? समास संज्ञा अभिसंबध्यते। एतस्य समास संज्ञा भवति। समास इत्येषा संज्ञा विभाषा भवति। तो समास संज्ञा अभिसंबध्यते अर्थात समास संज्ञा एतस्य विकल्पेन भवति। कदाचित् तत्र समासपदेन एतस्य व्यवहारः भवति, कदाचित् न भवति इत्यर्थः। वेदेपि तथा प्रतिपादितं। मेध्या पशुर्विभाषितो मेध्यो अनुड्वान् विभाषितः। अत्र वर्तते तो मेध्या पशु विभाषितः मेध्या पशु विभाषितः भवति, विकल्पेन तस्य विषय ग्रहणं भवति। मेध्या अनुड्वान् विभाषितः, तो अत्र किं जायते? नैतद् विचार्यते अनुड्वान् अननुड्वान् इति। अर्थात तत्र अनुड्वानस् अनुडुहः ग्रहणम् अननुडुहः वा ग्रहणम् एवं नास्ति। किं तर्हि? अत्र आलब्धभ्यः नालब्धभ्यः इति विकल्पः जायते। अर्थात अत्र अनुडुहः आलम्बनं भवतु न वा भवतु इति विचारः भवति। तत्र एवं विचारः न भवति अनुडुहः आलम्बनं भवेत्, अननुडुहः वा आलम्बनं भवेत्।
इत्थम् अत्र विचारः भवति। एवं रूपेण भाष्यकारः प्रतिपादितवान्। अग्रे तथैव विचारः भवति। कार्येषु युगपदन्वाचय यौगपत्यम्, अर्थात अत्र यथा पूर्वम् उक्तं पक्षद्वयम् आदाय अत्र विचारः भवति। नारायण, यतो हि केचन कार्यशब्दवादिनः वर्तन्ते, केचन नित्यशब्दवादिनः वर्तन्ते, तो उभयत्र विचारः जायते। ये कार्यशब्दवादिनः वर्तन्ते तेषां विषये तत्र आक्षेपः भवति। कार्यशब्देषु युगपदन्वाचयेन च यदुच्यते तस्य युगद्वचनता प्राप्नोति। अन्वाचय इति शब्दस्य अर्थः भवति समुच्चयः। यथा अर्थ तव्यत्तव्यानीयरः इति अत्र त्रयः प्रत्ययाः धातोः कथिताः सन्ति। तो एतेषां तत्र युगपदे प्रवृत्तिः स्यात् किं वा? एवं च ढक् च मण्डूकात्, अत्र मण्डूकात् शब्दात् तत्र ढक् प्रत्ययः, चकारत् कश्चन अन्यः प्रत्ययः, उभयोः प्रत्यययोः प्राप्तिर्भवति। अतः अत्र किं स्यात्? युगपद अन्वाचेन चेदुच्यते तस्य पुनर्युगपदवचनता प्राप्नोति। अर्थात एक कालावच्छेदेन समेषां प्रत्ययानां तस्याः प्रकृतेः विधानं स्यात्। किन्तु यस्य पुनः नित्याः शब्दाः, यस्य कृते तत्र नित्याः शब्दाः सन्ति, तर्हि प्रयुक्तानाम् असौ साधुत्वम् अन्वाचष्टे। अर्थात अस्मात् धातोः यः तव्यत् प्रत्ययः सोऽपि साधु, या तव्य प्रत्ययः सोऽपि साधु, या अनियर प्रत्ययः सोऽपि साधु, एवं रूपेण तत्र साधुत्व विधानं स्यात्। भाष्यकारः एतस्मिन् विषये अग्रे विचारयति। ननु यस्यापि कार्यः तस्यापि एष न दोषः। अर्थात ये कार्यशब्दवादिनः सन्ति तेषां मतेपि तत्र समुदायेन एतेषां प्रत्ययानां प्रयोगः न भवति। कथं न भवति? तो प्रश्नः जायते। प्रत्ययः परो भवति इत्युच्यते, न च एकस्याः प्रकृतेः अनेकस्य युगपत्परत्वेन सम्भवः अस्ति। यतो हि प्रत्ययः परश्च इति अधिकारसूत्रद्वयम्। तो यस्मात् शब्दात् धातोर्वा प्रत्ययानां विधानं भवति, ते प्रत्ययाः तस्याः प्रकृतेः तत्र पराः भवन्ति। तर्हि एकस्मात् प्रकृतेः एकः एव प्रत्ययः यदा भवति तदा परः भवितुमर्हति। अन्यथा प्रकृतेः परत्वं तत्र समुदायस्य न भवितुमर्हति। प्रथमः प्रत्ययः तत् प्रकृतेः परः स्यात्, द्वितीयः तृतीयस्य तत्र परः न भवेत्। तर्हि परश्च इति यः अधिकारः तस्य तत्र हानिर्स्यात्। अतएव प्रत्ययः परो भवति इत्युच्यते, न च एकस्याः प्रकृतेः अनेकस्य युगपत्परत्वेन सम्भवः अस्ति भाष्यकारः प्रतिपादयति। तदा उच्यते, भाष्यकारः अत्र विचारयति, एवं नास्ति। नापि ब्रूमः प्रत्ययमाला प्राप्नोति किं तर्हि कर्तव्यम् इति प्रयोक्तव्ये युगपद् द्वितीयस्य तृतीयस्य च प्रयोगः प्राप्नोति। अर्थात प्रत्यय सर्वेपि प्रत्ययाः एक कालावच्छेदेन तत्र भवन्ति इति मम कथनं नास्ति इति भाष्यकारः अत्र आक्षेप विषये कथयति। किं तर्हि कर्तव्यम् इति प्रयोक्तव्ये युगपत् यथा प्रथमस्य प्राप्तिर्भवति तथैव द्वितीयस्य प्राप्तिः स्यात्, तृतीयस्य प्रयोगः स्यात् इति तात्पर्यम्। भाष्यकारः कथयति नैष दोषः, अत्र दोषः नास्ति। अर्थगत्यर्थः शब्दप्रयोगः। शब्दप्रयोगः किमर्थं भवति? अर्थप्रत्यायनाय। तो यदा प्रथमः प्रत्ययः जाता, यथा क्री धातोः तव्यत् प्रत्ययः क्रियते, तेन कर्तव्यम् इति शब्दः सिद्ध्यति। अत्र तव्यत् प्रत्ययेन यस्य अर्थस्य बोधनं भवति तस्य अर्थस्य ज्ञानं तु जातमेव तव्यत् प्रत्ययेन। तस्यैव अर्थस्य प्रत्ययनाय
तव्य प्रत्यय से अनियर प्रत्यय से वा प्रयोगः न भविष्यति। कथम उक्तार्थानाम प्रयोगः इति नियमेन इति भाष्यकारः प्रतिपादयति। तथैव कथयति अर्थगत्यर्थः शब्द प्रयोगः अर्थम प्रत्याययिष्यामि इति शब्दः प्रयुज्यते। अनेन शब्देन अर्थस्य ज्ञानम् अहं करिष्यामि या अर्थस्य ज्ञानं कारयिष्यामि इति कृत्वा शब्दस्य प्रयोगः तत्र भवति। तत्र एकेनैव उक्तत्वात् अर्थात् एकेनैव प्रत्ययेन तस्यार्थस्य ज्ञानस्य सत्त्वात् तर्हि द्वितीयस्य प्रत्ययस्य तृतीयस्य प्रत्ययस्य च प्रयोगः एव न भविष्यति, स्वतः एव तस्य निवृत्तिः स्यात्। कथम् उक्तार्थानाम् अप्रयोगः इति नियमेन। अस्माद्धेतोः यथा तत्र नित्यशब्दवादे कश्चन दोषः नास्ति एवं कार्यशब्दवादेपि न कश्चन दोषः एव रूपेण तत्र प्रतिपादनं सञ्जातम्। भाष्यकारः पुनरपि तत्र प्रश्नम् उत्थापयति। आचार्य देशशीलनेन च तद्विषयत्वम्। आचार्यशीलनेन देशशीलनेन च यदुच्यते तस्य तद्विषयता प्राप्नोति। अत्र इको ह्रस्वो ङो गालवस्य इति प्राचाम् अवृद्धात् फिन् बहुलम् इति। अत्र गालवा अत्र आचार्यशीलनेन अत्र गालव तत्र इको ह्रस्वो ङो गालवस्य अत्र आचार्यस्य कथनं वर्तते। तो आचार्य मते तथा भवति। कुत्रापि देशविषयेपि चिन्तनमति प्राचाम् अवृद्धात् फिन् बहुलम्। अत्र देशशीलनं वर्तते, देशस्य कथनं वर्तते। तो गालवा एव ह्रस्वान् प्रयुञ्जुरन् प्राक्षुचैव फिन् स्यात्। अर्थात् गालवानां मते अत्र ह्रस्वस्य कथनं स्यात्, इको ह्रस्वो ङो गालवस्य इत्यत्र। एवं प्राचाम् अवृद्ध्यात् फिन् बहुलम् अत्र प्राचां मते एव फिन् प्रत्ययः स्यात्, अन्यस्य मते न स्यात्। तद्यथा जमदग्निर्वा एतत् पंचमम् अवदानम् अवाद्यत तस्मान् न जावदग्न्यः पंचावत्तं जुहोति। अत्र अयं वेदवाक्यम् इदं वेदवाक्यं वर्तते। जमदग्निर्वा एतत् पंचमम् अवदानम् अवाद्यत तो तस्मात् न अजामदग्न्यः पंचावत्तं जुहोति एवं अत्र विचारः वर्तते। तो यस्य पुनर्नित्याः शब्दाः तो एवं तो तत्र कार्यशब्दवाद तथा भवितुमर्हति, किन्तु यस्य पुनः शब्दाः यस्य अर्थात् यस्य मते शब्दाः नित्याः सन्ति तेषां तत्र गालवग्रहणस्य किं प्रयोजनं स्यात्। तदा उच्यते गालवग्रहणं तस्य पूजार्थं। तर्हि देशग्रहणं किं, देशग्रहणं कीर्त्यर्थं स्यात्। तस्य तात्पर्यम् इत्थं भाष्यकारः प्रतिपादितवान्। अत्र प्रदीपकारः कैयटः अपि एतस्मिन् विषये किञ्चित् विचारयति। स कथि आचार्यस्य देशस्य पुनः पुनः संकीर्तनम् आचार्य देशशीलनम् अर्थात् आचार्य देशस्य पुनः पुनः संकीर्तनम् एव आचार्य देशशीलनं भवति। तत्र तस्य शब्दस्य द्विविषयत्वमेव स्यात्। तथा यथा आचार्य विषयत्वम् आचार्य भिन्न विषयत्वं च। तो सर्वप्रयोक्तृप्रसंगे गालवस्यैव तत्प्रयोक्तृत्वम् इति नियमः भवति। यस्य पुनः अर्थात् अनादित्वात् शब्दव्यवहारस्य नित्यत्वपक्षे नास्ति प्रयोक्तु नियमः। अयमेव गालवः एव तस्य तादृशं प्रयोगं करोतु, अन्यः न करोतु एवं नियमः तत्र नित्यशब्दवादी न भवितुमर्हति। तो केवलं गालवः स्मर्तृत्वेन निर्दिष्टशास्त्रस्य प्रामाण्यं प्रतिपादयितु इति पूजार्थम् आचार्य। अर्थात् गालवः अपि एवं भूतं शब्दं प्रयुनक्ति इति तत्र सम्माननाय
गालवस्य ग्रहणं भवति शास्त्रस्य ह्यनाद्यर्थ प्रतिपादकत्वात् पूजा भवति। यतो हि शास्त्रम् अनाद्यर्थ प्रतिपादकं वर्तते, आद्यर्थ प्रतिपादिकं नास्ति। एवं कीर्तौ सत्यां तेषां सर्गव्यवस्थापनं स्थिरं भवति। अत्र कीर्तनम् अतएव देशकीर्तनं जायते। तो एवं रूपेण तत्र देशकीर्तन संबंधे कश्चन विचारः भाष्यकारेण उपस्थापितः नित्यशब्दवादे। अग्रेपि विचारः भवति, यतो हि एतत् समाधानं नित्यशब्दवादे तु संजातं, किन्तु कार्यशब्दवादे एतस्य विचारः कथं स्यात्? तत्र उच्यते ननु च यस्यापि कार्याः शब्दाः तस्यापि गालवग्रहणं पूजार्थं स्यात् देशग्रहणं कीर्त्यर्थम्। अर्थात एवं नास्ति यत् गालवग्रहणे तत्र प्रयोग वैकल्पिकत्वं स्यात्, देशग्रहणे प्रयोग वैकल्पिकत्वं स्यात्। यथा नित्यशब्दवादे तत्र गालवग्रहणं पूजार्थं वर्तते, सम्मानार्थं वर्तते, तथैव देशग्रहणं कीर्त्यर्थं वर्तते। तो कार्यशब्दवादेपि तथैव वर्तते। शब्दः तस्यापि गालवग्रहणं पूजार्थं वर्तते, देशग्रहणं कीर्त्यर्थं वर्तते। अत्र कैयटः एतस्य विषये चिन्तयति, कथयति, सम्पादयति। कार्यपक्षेपि पूजा शक्यते व्याख्यातुं। कथं? यस्माद् गालवेन ह्रस्वत्वं प्रयुक्तं तस्मात् त्वमपि प्रयुङ्क्ष्व इति स्तुतिः। यथा गालवः अत्र ह्रस्वं कथयति, तथैव भवान् अपि यः प्रयुक्ता वर्तते सोऽपि तत्र ह्रस्वत्वं प्रयुनक्तु। एवं रूपेण तत्र गालवस्य पूजार्थत्वम् एवं देशस्य संकीर्तनत्वमपि सम्पद्यते। तत्कीर्तने च द्वेधा अप्रतिपत्तिः। तत्कीर्तने च द्वैधं शब्दानाम् अप्रतिपत्तिः स्यात्। अत्र आक्षेपः भवति। इच्छामश्च पुनराचारग्रहणेषु देशग्रहणेषु च द्वैधं शब्दानां प्रतिपत्तिः स्यात् इति तच्च न सिद्ध्यति। तो तत्कीर्तने द्वेधा अप्रवृत्तिः स्यात्, अर्थात तत्र इच्छामः पुनः आचारग्रहणेषु देशग्रहणेषु द्वैधं शब्दानां प्रतिपत्तिः, अर्थात तत्र आचारग्रहणेषु प्रवृत्तिः स्यात्, देशग्रहणेषु प्रवृत्तिः स्यात् इति इच्छामः, किन्तु तच्च न सिद्ध्यति। तस्य सिद्धि तथा एवं रूपेण न भवितुमर्हति। एवमपि तत्र आक्षेपस्य कथनं जायते, यस्य समाधानविषये वयं तत्र विचारयामः कथम् एवं भूतः विचारः स्यात्। अत्र कैयटः अत्र विचारयति, कार्यपक्षेपि अयमर्थः स्यात् यस्मात् गालवेन ह्रस्वत्वं प्रयुक्तं तस्मात् प्रयोक्तव्यमिति। ततश्च ह्रस्वत्वस्य विकल्पः न स्यात्। एवं रूपेण विचारो भवति। नित्यत्वपक्षे तु गालवः ह्रस्वत्वस्य स्मरता, अन्यः दीर्घस्य स्मरता। एवं रूपेण तत्र विचारः स्यात्। फलतः नित्यत्वपक्षे एव समाधानं सम्यक्तया भवितुमर्हति गालवग्रहणस्य देशग्रहणस्य च। अतः नित्यत्वपक्षः एव समर्थनीयः। अयं यः पक्षः वर्तते, द्वितीयः पक्षः कार्यशब्दवादिनः यः पक्षः, सः उचितः नास्ति। एवं रूपेण अत्र समाधानं भाष्यकारेण कैयटेन नागेशभट्टेन च अत्र कृतं वर्तते। अनन्तरं सूत्र प्रत्याख्यान विषये चर्चा वर्तते। एतत् सूत्रस्य प्रत्याख्यानं भवति। अशिष्यो वा विदितत्वात्, अर्थात विभाषा शब्दस्य विभाषा या संज्ञा वर्तते निषेधस्य विकल्पस्य च, तत्र संज्ञा विधानं किं वर्तते? अपूर्व विधानम्। अपूर्वस्य संज्ञाकरणं भवति। एवं भूता संज्ञा तत्र अप्रसिद्धा एतस्य तत्र पदार्थस्य वा पदस्य वा तत्र शास्त्रे पदस्य अन्यत्र पदार्थस्य वर्तते, तस्य नूतनं संज्ञाकरणं क्रियते। किन्तु चेत् तस्याः तादृशी संज्ञा लोके प्रसिद्धा भवति तर्हि संज्ञाविधानं व्यर्थं वर्तते।
अत्रापि तथैव निषेधस्य विकल्पस्य च या विभाषा संज्ञा सा लोके प्रसिद्धा वर्तते। तो यदा लोके नैव लोक प्रसिद्धार्थस्य ग्रहणं स्वयमेव तत्र विभाषा पदेन स्यात् तर्हि निषेधस्य विभाषा इति संज्ञा भवति, विकल्पस्य विभाषा इति संज्ञा भवति। एतत् कथनस्य का आवश्यकता? एवं रूपेण भाष्यकारः एतस् सूत्रस्य प्रत्याख्यानं विदधाति। स कथयति अशिष्यो वा पुनरयं योगः, अर्थात् अयं योगः न कर्तव्यः। किं कारणं? विदितत्वात्। यः स्वयमेव सर्वत्र तादृशः अर्थः तस्य संज्ञा वर्तते एव, तत्र अपूर्वस्य योग अस्य योगस्य असत्वात् अत्र अयं योगः न करणीयः इत्यर्थः। यद अनेन योगेन प्रार्थे तस्यार्थस्य विदितत्वात्, अर्थात यत् अनेन योगेन अर्थात नवीति विभाषा इति सूत्रेण यत् प्रार्थ्यते अर्थात यत् संपाद्यते तस्यार्थस्य निषेध विकल्पार्थस्य विभाषा पदेन पूर्वमेव व्यवहारः तादृशः वर्तते एव। ये पि ह्येतां संज्ञां नारभन्ते ते विभाषा इत्युक्ते अनित्यत्वम् अवगच्छन्ति। अर्थात ये विभाषा इति संज्ञां ये अन्ये वैयाकरणाः अन्ये वा जनाः एति न निषेधस्य विकल्पस्य च विभाषा संज्ञा भवति एवं भूतां कमपि संज्ञां ये नारभन्ते न स्वीकुर्वन्ति न कुर्वन्ति तेपि तत्र अनित्यत्वं विभाषा कथनेन अवगच्छन्ति। तर्हि किमर्थम् एतस्य प्रयोजनं वर्तते? कुत्र एतादृशं वर्तते? वेदे तथा वर्तते। याज्ञिकाः तत्र याज्ञिकाः खल्वपि संज्ञाम् अनारभमाणाः विभयशेत्येन अनित्यम् अवगच्छन्ति। यथा याज्ञिकाः सन्ति तो यज्ञ विषये यानि शास्त्राणि सन्ति, यदा तत्र श्रौतसूत्राणि सन्ति, शूल्यसूत्राणि सन्ति, धर्मसूत्राणि सन्ति, गृह्यसूत्राणि सन्ति, तत्र कुत्रापि विभाषा इति संज्ञायाः कथनं न वर्तते। तथापि विभाषा पदस्य तत्र व्यवहारः जायते। विभाषा पदेन विकल्पस्य ग्रहणमपि भवति। कुत्र भवति तथा? यथा मेध्यः पशुर्विभाषितो मेध्यो अनड्वान् विभाषितः। अत्र विभाषा इति पदेन विकल्पस्य ज्ञानं स्वयमेव भवति। यथा आलब्धभ्यः नालब्धभ्यः इति गम्यते स्वयमेव। तो किमर्थं विभाषायाः करणं वर्तते? आचार्य खल्वपि संज्ञाम् आरभमाणा भूयिष्ठम् अन्यैरपि शब्दैरेतम् अर्थं संप्रत्यायते। स्वयमेव पाणिनिः अपि यद्यपि विभाषां संज्ञां करोति किन्तु सर्वत्र विभाषा पदेनैव वैकल्पिकत्वं नेच्छति। कुत्रापि वा इति पदं पठति, कुत्रापि विभाषा इति पदं पठति, कुत्रापि अन्यतरस्याम् इति पदं पठति, कुत्रापि अन्येषां तत्र एकेषाम् इति पदं पठति, क्वचित् तत्र उभयथा इति पदं पठति, क्वचित् बहुलम् इति पदं पठति। चेत् विभाषा इति कथनं भगवता भाष्यसूत्रकारेण तत्र संज्ञात्वेन अभिमतं स्यात् तर्हि सर्वत्र विभाषा पदस्य व्यवहारः सूत्रे स्यात्। कथं बहुलम् इति पदम्, अन्यतरस्य इति पदम्, उभयथा इति पदं, वा इति पदम्, एकेषाम् इति पदम्, एतेषां तत्र आश्रयणस्य का आवश्यकता? तो तथापि सूत्रकारेण एतेषां भिन्न शब्दानां विभाषा पर्यायिनां यत् कृतवान् तेन ज्ञायते विभाषा इति संज्ञाकरणम् उचितं नास्ति। तत्र तां संज्ञां विनापि कार्यस्य सिद्धे सत्वात् तथा प्रयोगस्यापि दर्शनात्। तो एवं रीत्या अत्र एतत् सूत्रं प्रत्याख्यायते। तो अत्र एतत् सूत्रस्य प्रत्याख्यानं भवति। किमपि अन्यत् वा एतस्य सूत्रस्य प्रयोजनं वर्तते, एतस्मिन् विषये वयम् अनन्तरं चिन्तनं करिष्यामः अन्यस्मिन् दिने, अर्थात् तत्र आगामिनि दिने। श्वः तत्र प्रतिपत्तिथिः तत्र भविता, अतः अध्ययनं भवेत्। अनन्तरं द्वितीयायां तिथौ अत्र चिन्तनं स्यात्। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।